करिष्यमानस्य कर्मणः निर्विघ्नेन परिसमाप्त्यर्थम् आदौ श्रीमहागणपतिं ध्यायामि। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो विनायकः धूमकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैकानि नामानि यः पठेत् शृणुयादपि। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। अभीप्सितार्थसिद्ध्यर्थम् पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। अनेन ध्यानेन महागणपतिः प्रीयताम्। वास्तुपुरुषध्यानम् पूर्वमासीन् महानुग्रहः सर्वभूतभयङ्करः सदेवैर्निहतो भूमौ स वास्तुपुरुषस्मृतः। यावद्भूमिस्थिरा लोके तावद्वास्त्वसुरस्थितः। संहारे तु लयं याति देवैः सर्वग्रहादिभिः। विस्तरोऽस्य समन्ताश्च शतकोटिस्तु योजनः। संस्थितोऽसौ धरां व्याप्य प्रोत्थानः कृष्णवर्णकः। वास्त्वीश नामा असुरोऽधिकायो देवैः पुरा दत्तवरोऽभिपूज्यः। शेतेश भूम्यां प्रविसार्य पादौ हस्तौ तथाधो वदनः सदैव। ईशानेस्य शिरो निवेशितमभूत् वास्तोष्पतेर्मारुते। वह्नौ चापि करद्वयं पदयुगम् नक्तं चराशास्थितम्। अन्धकासुरसङ्ग्रामे पुरा क्रुद्धस्य शूलिनः अपतच्छ्वेदपानीयम् ललाटात् भुवि भीषणम्। आकुञ्चितकरं वास्तुम् उत्थानमसुराकृतिम्। स्मरेत् पूजासु कुड्यादि निवेशेत्वधराननम्। जानुनीकोत्पराशक्ते दिशि वातहुताशयोः। मैत्र्यां पादपुटौ रौद्र्यां शिरोऽस्य हृदयेऽञ्जलिः। सङ्कल्पः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्न उपशान्तये। ममोपात्त समस्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थम् शुभे शोभने मुहूर्ते आद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे 28तमे कलियुगे
प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादिषष्टिसंवत्सराणां मध्ये नाम संवत्सरे अयने ऋतौ मासे पक्षे शुभतिथौ वासरयुक्तायां नक्षत्रयुक्तायां शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ ममोपात समस्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थम् विशेषतः अस्माकं सहकुटुम्बानां क्षेमस्थैर्य वीर्यविजय आयुरारोग्य ऐश्वर्याणामभिवृद्ध्यर्थम् धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यार्थसिद्ध्यर्थम् सर्वाभीष्टशान्त्यर्थम् सर्वाभीष्टसिद्ध्यर्थम् समस्त मङ्गलावाप्त्यर्थम् अस्मिन् गृहे विद्यमान दारुपाषाणादि समस्त गृहनिर्माण उपकरणद्वारा जनित सकलदोष शापादिनिवृत्त्यर्थम् आदित्यादि नवग्रहदेवतानाम् अनिष्टनिरसनद्वारा शुभफलप्रदातृत्वसिद्ध्यर्थम् हितदृष्टि अहितदृष्टि परदृष्टि क्रूरदृष्टि वञ्चकदृष्ट्यादि सकलदृष्टिबाधा उपशमनार्थम् हितशत्रु अहितशत्रु परशत्रु अन्तःशत्रु बहिःशत्रु स्नेहशत्रु इत्यादि समस्त शत्रुबाधा निरसनार्थम् अस्मिन् गृहे निवसितानां मनसि दुःखं विना कष्टं विना पापं विना सुखजीवनप्राप्त्यर्थम् धनकनक वस्तुवाहन लक्ष्मीकटाक्षसिद्ध्यर्थम् शङ्खनिधि पद्मनिधि सहित कुबेरसम्पदवाप्त्यर्थम् श्रुति स्मृति पुराणोक्त फलप्राप्त्यर्थम् मम पुत्रपौत्रादिसहितस्य अस्मिन् नूतनगृहे चिरकाल